ह्यः प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति सूत्र घटकस्य मात्र पदस्य प्रयोजन विषये विशिष्टा चर्चा अस्माभिः संपादिता। ताम चर्चां पुनः स्मरामि। एवंच अद्यैव मात्र ग्रहणस्य प्रयोजनं निरूपणानन्तरं सूत्रस्यास्य समग्रस्य व्याख्यानम् अत्रैव समापयिष्यामीति मे संकल्पः। तर्हि मात्रग्रहणस्य किं प्रयोजनं प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रातिपदिकार्थ मात्रे लिंगमात्राद्याधिक्ये परिमाण मात्रे वचन मात्रे इत्यत्र सर्वत्रापि मात्र शब्दस्य योगः। तर्हि यदि मात्रपदं न दीयते अन्येन केनचित् उपायेनापि मात्रपदेन लभ्यते तदा मात्रग्रहणस्य किं प्रयोजनमत्र सूत्रे। तदा नागेशभट्टः पूर्वं मात्रग्रहणं विना मात्रार्थः कथं लभ्यते इति पूर्वस्मिन् दिने अस्माभिः विवेचितम्। नागेशभट्टेनापि महता वैदुष्येन मात्रपदाभावे मात्रपदार्थः निरूपितः दृष्टान्तमुद्रया। केवलं स्मरणार्थं भवतां सर्वेषां संस्मरणे अयं विषयः आगच्छेत्। भवतां सर्वेषां संस्मरणार्थं पुनः संक्षेपेण तं विषयम् अनूद्य अनुवादं च विधाय अग्रिमां पंक्तिम् अहम् उपस्थापयिष्यामि। तर्हि मया उत्पादितं सौजस्मौट् इति सामान्येन सूत्रेण सर्वत्रापि प्रथमादि विभक्तीनाम् उत्पत्तिः सिद्धा। कस्मिन्नर्थे तर्हि कर्माद्यर्थे प्रातिपदिकार्थे च सामान्येन सूत्रेण विभक्तिः सिद्धा इति। यदि विभक्तिः सिद्धा अर्थश्च सिद्धः तदा इमानि सूत्राणि कारकप्रकरणे विभक्तिविधायकानि तत्तदर्थे विभक्तिविधायकानि इमानि सूत्राणि किमर्थानि तदा नागेशभट्टेन व्याख्यातं सर्वाण्यपि इमानि सूत्राणि नियमपराणि। यदि नियमपराणि तर्हि नियमस्य स्वरूपं कीदृशं वर्तते तदा दृष्टान्तमुद्रया नागेशेन उक्तं यथा कर्मणि द्वितीया इति सूत्रे नियमस्य तावद् द्वे स्वरूपे वर्तेते। नियमस्य प्रथमं स्वरूपं कर्मण्यो द्वितीया, नियमस्य द्वितीयं स्वरूपं कर्मणि द्वितीयैव। यथा कर्मण्यो द्वितीया इति लाभः भवति यतो हि कर्मणि द्वितीया सूत्रं व्यर्थं सन् नियमयति। यत् कर्मण्यो द्वितीया एवं भूतः नियमः तदा कर्मणि अर्थे तृतीयादि विभक्तिः न भवति। एवंच तथैव यथा कर्मण्यो द्वितीया इति कथनेन कर्मत्वाभाव समानाधिकरणम् अर्थान्तरं व्यावृत्तं भवति एवकारेण। एवकारस्य उच्चारणं कर्मणि द्वितीया सूत्रे नास्ति। भवन्तः स्मरन्तु कर्मणि द्वितीया इति सामान्यं सूत्रं तत्र मात्रग्रहणं नास्ति। मात्रग्रहणं विनापि नियमेन एवकारः लभ्यते। यदि नियमेन एवकारः लभ्यते तर्हि कर्मण्येव द्वितीया कर्मणि सत्येव द्वितीया एतादृशं नियमस्वरूपं नागेशेन प्रादर्शि। तर्हि कर्मण्येव द्वितीया इति कथनेन कस्य व्यावृत्तिः तदा नागेशेन उक्तं शेखरग्रन्थे कर्मत्वाभाव समानाधिकरण अर्थान्तरस्य व्यावृत्तिः। यस्मिन् यत्र कुत्रापि कर्मत्वं नास्ति एवं अन्यत् किमपि वर्तते कर्मत्वाभाव समानाधिकरण अर्थान्तरं। यत्र कर्मत्वं नास्ति अर्थान्तरम् अस्ति तस्य व्यावृत्तिः। यथा मया उक्तमेव रामेण बाणेन हतो वाली इत्यत्र रामेण बाणेन इति उभयत्रापि तत्र द्वितीया न भवति यतो हि तत्र कर्मत्वं नास्ति अर्थान्तरं विद्यते। अतः कर्मत्वाभाव समानाधिकरणस्य अर्थान्तरस्य सत्त्वे तत्र द्वितीयादि विभक्तिः न भवति। कर्मण्यो द्वितीया इति कथनेन द्वितीय व्यावृत्तिः भवति। अर्थान्तरस्य व्यावृत्तिः करणादौ तावत् द्वितीया न भवति। यथा कर्मत्वाभाव समानाधिकरणम् अर्थान्तरं कर्मण्यो द्वितीया इति नियमेन व्यावर्तते तथैव प्रातिपदिकार्थे एव प्रथमा इत्याकारकः यः अभिप्रेतः नियमः तेन नियमेन यदि उच्येत प्रातिपदिकार्थत्वाभाव समानाधिकरणार्थान्तरं तदा असंगतम्। यतो हि प्रातिपदिकार्थाभावः कुत्रचित् न मिलिष्यति।
प्रातिपदिकार्थः न स्यात् अर्थान्तरं स्यात् एतादृशं स्थलं न क्वचित् मिलिष्यति। यतोहि सर्वेषु सर्वत्रापि प्रातिपदिकादेव विभक्तिः विवक्षिता। यदि प्रातिपदिकाद् विवक्षिता तर्हि प्रातिपदिकात् प्रातिपदिकार्थः स्थास्यत्येव। एतावता प्रातिपदिकार्थाभाव समानाधिकरण अर्थान्तरस्य व्यावृत्तिः न भविष्यति, तस्य सर्वथा असंभवात्। अतः प्रातिपदिकार्थे एव प्रथमा इति कथनेन कस्य व्यावृत्तिः व्यावर्त्यस्य अप्रसिद्ध्या यदि उच्येत अनर्थकस्य व्यावृत्तिः अनर्थकेभ्यः निपातेभ्यः प्रथमा नागच्छेत इदम एव व्यावर्त्यं प्रातिपदिकार्थे एव प्रथमा इति वाक् एवकारस्य व्यावर्त्यं तदपि वक्तुम् अशक्यं। कथं? यदि अनर्थकेभ्यः निपातेभ्यः प्रथमा नैव आगमिष्यति तदा शपूर्वायाः प्रथमायाः विभाषा इदं सूत्रं धार्मिकोऽसि त्वं धार्मिकोऽसि वै त्वं त्वा सुखं प्राप्नोति इत्याकारके वाक्ये त्वाम इत्यस्य स्थाने त्वा आदेशो न भविष्यति सपूर्वायाः प्रथमायाः। यतोहि तत्र त्वाम इत्यस्मात् पूर्वं प्रथमान्तम् अपेक्षितं वर्तते। धार्मिकोऽसि यतः धार्मिकोऽसि वै त्वा सुखं प्राप्नोति, तर्हि त्वा सुखं प्राप्नोति त्वा इत्यस्य यः आदेशः जातः अयं त्वादेशः तदैव भविष्यति यदा त्वाम इत्यस्मात् पदात् पूर्वं किमपि प्रथमान्तं स्यात्। तर्हि त्वाम इत्यस्मात् पदात् पूर्वं वै इत्याकारकं निपातस्वरूपं विद्यते, किन्तु सः निपातः अनर्थकः। भवद्भिः उक्तमेव अनर्थकेभ्यः निपातेभ्यः प्रथमा नैव भविष्यति। यदि अनर्थकेभ्यः निपातेभ्यः प्रथमा नैव भविष्यति तर्हि वै इति निपातेन प्रथमा नागमिष्यति। यदि प्रथमा नागमिष्यति तर्हि त्वाम इत्यस्मात् पदात् पूर्वं प्रथमान्तं किमपि पदं नास्ति। अतः प्रथमान्तस्य पूर्वस्य भावे पूर्वस्मिन् प्रथमान्तस्य पदस्य भावे त्वाम इत्यस्य स्थाने सपूर्वायाः प्रथमायाः विभाषा इति सूत्रेण विकल्पेन त्वादेशो न भविष्यति। अतः प्रातिपदिकार्थे एव प्रथमा इति वाक्येन अनर्थकेभ्यः प्रथमा न स्यात् इति व्यावर्तुम् अशक्यम्। अतः व्यावर्तेन अनर्थकस्य निपातस्य ग्रहणं सर्वथा दुस्सकम्। अतः तत्र अनर्थकेभ्यः निपातेभ्यः इति वक्तुम् अशक्यं। तस्मात् प्रातिपदिकार्थे एव प्रथमा इत्यस्य व्यावर्त्यं किमस्ति इति प्रश्नः जातः। यदि प्रातिपदिकार्थे एव प्रथमा इत्यस्य व्यावर्त्यं किं यदि किमपि व्यावर्त्यं नास्ति तदा मात्रग्रहणं व्यर्थमेव। यतोहि मात्रग्रहणस्य लाभः नियमेन तावत् जातः। यथा मया उक्तं पूर्वं पति समास एव इति वाक्ये एवकारः इष्टः आसीत्। नियमेन एवकारः लभ्यते तत्सूत्रे एवकारग्रहणं किमर्थं? धातोस्तन्निमित्तस्य इत्यत्रापि एवकारग्रहणं वर्तते, नियमेन आगमिष्यति किमर्थम् उपात्तं। तथैव अत्रापि प्रातिपदिकार्थे एव प्रथमा इति कथनेन प्रातिपदिकार्थेतरस्य व्यावृत्तिः लिंगाधिक्यस्य व्यावृत्तिः एतत् सर्वं भवितुमर्हति। तर्हि मात्रग्रहणं किमर्थं? यदि मात्रग्रहणं किमर्थं तदा नागेशभट्टः कथयति मात्रग्रहण बलात् इष्टः नियमः कर्तव्यः, अभीष्टः नियमः विवक्षितः नियमः कर्तव्यः। एतावत् पर्यन्तं पूर्वस्मिन् दिने अस्माभिः तावद् उक्तमासीत्। इदानीं शेखरग्रन्थे नागेशभट्टः कथयति तत्सत्त्वे इत्यस्य अर्थः मात्रग्रहणसत्त्वे। यदि मात्रग्रहणं न स्यात् तर्हि अभीष्ट नियमस्य प्राप्तिः न स्यात्। अतः अभीष्टस्य नियमस्य प्राप्तिः यथा स्यात् तदर्थं मात्रग्रहणं। मात्रग्रहणसत्त्वे कीदृशः नियमः? अतः मात्रग्रहणबलात् अयं नियमः आगच्छति प्रातिपदिकार्थे एव प्रथमा। प्रातिपदिकार्थे एव प्रथमा इत्यत्र मात्रग्रहणबलात् कीदृशः नियमः आगच्छति कर्मादियोग्यराहित्य। शेखरे उक्तं कर्मादियोग्यार्थक प्रातिपदिकात् चेत् तदा तद्रहित स्वार्थे
इति शेखरस्य इदं वाक्यम कर्मादि योग्यार्थक प्रातिपदिकात् चेत प्रथमा तदा तदरहित स्वार्थे इति तत्सत्वे मात्र ग्रहण सत्वे एतादृशस्य नियमस्य सत्वे न दोषः। कुत्र न दोषः? मात्र ग्रहण सत्वे कुत्र न दोषः? कटम करोति इत्यादिषु स्थलेषु न दोषः। यतो हि इदानीं ध्येयं कटम करोति इत्यत्र कर्मत्व योग्यार्थक प्रातिपदिकं वर्तते। कट इत्याकारकं प्रातिपदिकं कटम करोति इति वाक्यं वर्तते। कट इत्याकारकं प्रातिपदिकं कर्मत्व योग्यार्थकं कर्मत्वस्य अन्वय कर्मत्व पदार्थान्वयस्य योग्यता कट पदार्थे वर्तते। अतः कर्मत्व योग्यार्थकं प्रातिपदिकं कट इत्याकारकं प्रातिपदिकं तस्मात् प्रातिपदिकात् प्रथमा नागमिष्यति। कथं तत्स्वार्थे आगमिष्यति प्रथमा यत्र कर्मत्वाद्याधिक्यं न भविष्यति। इदमेव मात्र ग्रहणस्य प्रयोजनम्। यतो हि प्रातिपदिकार्थे एव प्रथमा कथनेन व्यावर्त्यं न किमपि व्यावर्त्यं नास्ति। व्यावर्त्यस्य अभावात् कर्मण्यो द्वितीया इत्याकारकः यथा नियमः तथा नियमो न भविष्यति। तस्मात् मात्रग्रहणं कृतं वर्तते। मात्रग्रहण बलात् तत्र प्रातिपदिकार्थे एव इत्याकारकः नियमः यदा क्रियते मात्रग्रहण बलात् तदा मात्रग्रहणस्य सार्थक्यम् आगच्छति। कथम कर्माद्याधिक्ये प्रथमायाः व्यावृत्तिः कटं करोति इत्यादौ कर्माद्याधिक्ये प्रथमायाः व्यावृत्तिः तर्हि प्रथमायाः व्यावृत्तिः कर्माद्याधिक्ये न स्यात् अतएव मात्रग्रहणं वर्तते। एवंच कर्म प्रातिपदिकार्थे एव प्रथमा एवं भूतः नियमः स्यात्। प्रातिपदिकार्थे प्रथमैव इत्याकारकः नियमः सूत्राभिप्रेतः नास्ति इत्येतद् द्योतयितुं मात्रग्रहणम्। इदानीं पुनः अहं स्मरामि। मैं आपको एक विशेष बात बताना चाहता हूं, इसलिए मैं थोड़ी बात हिंदी में कहना चाहता हूं क्योंकि यह ग्रंथ इस अंश में बहुत कठिन है। नियम जब किसी सूत्र के द्वारा होता है, जैसे कर्मणि द्वितीया और प्रातिपदिकार्थे प्रथमा, कर्मण्यो द्वितीया कर्मणि द्वितीयैव, प्रातिपदिकार्थे व प्रथमा प्रातिपदिकार्थे प्रथमैव, ये दो तरह के नियम महाभाष्यकार ने बताया है। और नागेश भट्ट ने अपने भाष्य प्रदीपोद्योत में ये सारे नियम जो है स्पष्टतया व्याख्यात हैं, जिनको यहां पर बड़े संक्षेप में रखा है। इसलिए मैं ये बात बता रहा हूं कि आप दोनों नियमों को अच्छी तरह से पहले बैठाएंगे तब ये आगे का ग्रंथ लग सकता है। थोड़ा सा ये वाक्य है, देखिए, नियम कारक में जो नियम बताए गए हैं वो दो प्रकार के नियम हैं, एक अर्थ नियम और दूसरा प्रत्यय नियम। ये आप जाने रहे। अर्थ नियम और प्रत्यय नियम। प्रत्यय नियम सूत्रकार को अभिप्रेत है, अर्थ नियम भाष्यकार को अभिप्रेत है। ये दोनों के पक्ष अलग अलग हैं। सूत्रकार को प्रत्यय नियम मंजूर है। क्यों? सूत्रकार संबोधने च और मात्र ग्रहण किया है। यदि उनको प्रत्यय नियम अभिप्रेत नहीं होता तो संबोधने च सूत्र बनाते नहीं, क्योंकि अर्थ नियम मान करके भाष्यकार ने मात्र ग्रहण को और संबोधने च का खंडन किया है। मैं दोनों नियमों को आपको ये बताना चाहूं कि अर्थ नियम किसको कहते हैं, प्रत्यय नियम किसको कहते हैं। नियमो दुविधा, अर्थ नियमः प्रत्यय नियमश्च। तो देखिए, एक शिष्ट पुरुषों का व्यवहार है। शिष्ट पुरुषों ने नियम के विषय में एक परंपरा चला दी है। अर्थ नियम में एवकार कहां रहेगा, प्रत्यय नियम में एवकार कहां रहेगा। तो शिष्ट पुरुषों ने कहा यत्र एवकारः ततो अन्यत्र नियमः। ये एक अभियुक्त पुरुषों का व्यवहार है। तो शिष्टोक्ति के द्वारा हम जानते हैं कि जहां एवकार है उससे भिन्न में नियम होता है। जैसे मैं आपको उदाहरण बताऊं, जैसे आपने एवकार द्वितीया में लगाया, कर्मणि द्वितीयैव, ये आपने एवकार लगाया। यहां केवल एवकार को लेकर के अभी चर्चा है। यद्यपि यह अन्ययोग व्यवच्छेद है कि अवयोग व्यवच्छेद, इसकी मैं चर्चा नहीं कर रहा हूं क्योंकि क्लेश बढ़ जाएगा। तो कर्मणि द्वितीयैव जब एवकार प्रत्यय के साथ लगेगा तो यत्र एवकारः ततो अन्यत्र नियमः, तो एवकार प्रत्यय में लगा है, इसलिए इसको अर्थ नियम कहा जाए। आप मेरी बात समझ रहे होंगे। यत्र एवकारः, कहां एवकार? कर्मणि द्वितीयैव की द्वितीया, द्वितीया माने प्रत्यय, अम औट्सस। तो जब हम प्रत्यय बोधक पद में एवकार लगाते हैं तो उस वो नियम प्रत्यय नियम नहीं होता, वो अर्थ नियम होता है। ऐसा यत्र एवकारः ततोन्यत्र नियमः, ऐसा शिष्ट पुरुषों का कथन है।
तो शिष्ट पुरुषों के कथन के माध्यम से यह हम जानते हैं कि एवकार यदि द्वितीया में लगेगा तो अर्थ नियम होगा, एवकार यदि अर्थ में लगेगा तो प्रत्यय नियम होगा। जैसे जब हम द्वितीया में एवकार नहीं लगाते, कर्म में लगाते हैं, कर्मण्येव द्वितीया कहते हैं, ये प्रत्यय नियम है। क्यों? एवकार कहां लगा? अर्थ में लगा। कर्म एक अर्थ है, कर्मत्व कर्म यह अर्थ है। यदि कर्म अर्थ है तो अर्थ के साथ यदि एवकार लग रहा है तो यत्र एवकारः अर्थे एवकारः ततो अन्यस्मिन् नियमः माने प्रत्यय नियमः। यदि अर्थ में एवकार है तो वह प्रत्यय नियम कहा जाता है, यदि प्रत्यय में एवकार है तो अर्थ नियम कहा जाता है। ये नियम की एक परिभाषा है। अर्थ नियम मान करके भाष्यकार ने मात्र ग्रहण का खंडन कर दिया। प्रत्यय नियम मान करके मात्र ग्रहण की आवश्यकता है, तो प्रत्यय नियम से मात्र ग्रहण आवश्यक है, इसका मतलब सूत्रकार ने मात्र ग्रहण किया है, इससे सूत्रकार को प्रत्यय नियम ये अभिप्रेत है। अर्थात प्रत्यय नियम यदि प्रातिपदिकार्थ में एवकार लगाएंगे तो कहां लगेगा? अर्थ में। प्रातिपदिकार्थे एव प्रथमा, यह प्रत्यय नियम है क्योंकि एवकार अर्थ में लगा है। प्रातिपदिकार्थे एव प्रथमा कहने से मात्र की आवश्यकता है। यदि मात्र नहीं रखेंगे, प्रातिपदिकार्थे प्रथमा कहेंगे तो कर्मत्वादि जो अर्थबोधक शब्द होंगे वहां भी प्रथमा प्राप्त होगी। अर्थात कटम करोति के कट में भी प्रथमा प्राप्त होगी। प्रातिपदिकार्थे प्रथमा यदि मात्र नहीं रखते हैं, और यदि मात्र रख देते हैं तो मात्र ग्रहण के बल पर अर्थ होता है कर्मत्वादि योग्यार्थक प्रातिपदिकात चेत प्रथमा तदा तदरहित स्वार्थे। माने कर्मत्वादि योग्यार्थक प्रातिपदिक है कट, यदि उससे प्रथमा होगी तो कर्मत्वादि रहित स्वार्थ होना चाहिए, माने प्रातिपदिकार्थ होना चाहिए। तो कर्मत्व रहित स्वार्थ माने प्रातिपदिकार्थ रहेगा तभी प्रथमा होगी। इससे इष्ट सिद्धि हुई कि कर्मत्वाद्यर्थ में प्रथमा न हो, इसलिए मात्र रखा गया है। आदिना संबोधनाधिक्य भी लेना है। जैसे हे राम में प्रातिपदिकार्थ से इतर संबोधन ज्यादा है। प्रातिपदिकार्थे एव कहने से जो मात्र लगा हुआ है, इस मात्र से कर्मत्वादि अर्थ, तो कर्मत्वादि के आदि पद से संबोधन लिया। संबोधन रूप अर्थ जो है हे राम में बैठा है, इसलिए संबोधन रूप अर्थ के रहने के कारण प्रातिपदिकार्थे एव प्रथमा इस प्रकार के प्रत्यय नियम से प्रथमा नहीं प्राप्त है। इसलिए भगवान सूत्रकार ने संबोधने च सूत्र बनाया है। इसलिए जाने रहिए कि जब प्रत्यय नियम होता है तो मात्र ग्रहण की आवश्यकता है और संबोधने च सूत्र की आवश्यकता है। लेकिन यदि अर्थ नियम होता है तो वहां मात्र ग्रहण की आवश्यकता नहीं है और संबोधने चा की आवश्यकता नहीं है। भगवान भाष्यकार को अर्थ नियम अभिप्रेत है, भगवान सूत्रकार को प्रत्यय नियम अभिप्रेत है। यत्र एवकारः ततो अन्यत्र नियमः प्रातिपदिकार्थे एव प्रथमा इति प्रत्यय नियमः प्रातिपदिकार्थे प्रथमैव इति अर्थ नियमः कर्मण्येव द्वितीया इति प्रत्यय नियमः कर्मणि द्वितीयैव इति अर्थ नियमः इति एवं भूतस्य नियमस्य प्रतिपादनम महाभाष्यकारेणापि स्वयं नागेश भट्टेनापि अत्र क्रियते। अत्र शेखर ग्रंथे किम लिखति शेखरकारः इदानीं भवन्तः शृण्वन्तु। तत्सत्त्वे मया पूर्वमेव तत्पदेन किं ग्राह्यं मात्र ग्रहणम्। तत्सत्त्वे इत्यस्य अर्थः मात्र ग्रहण सत्त्वे। यदि एतस्मिन् सूत्रे मात्र ग्रहणं क्रियते तदा नियमस्य स्वरूपं किं भविष्यति? प्रातिपदिकार्थ मात्रे प्रातिपदिकार्थे एव। तर्हि एवकारः क्व आगतः? अर्थे आगतः। यत्र एवकारः ततो अन्यत्र नियमः, अर्थात् अयं नियमः प्रत्यय नियमः। यदि प्रत्यय नियमः तर्हि प्रत्यय नियमेन किं भविष्यति? प्रातिपदिकार्थे एव इति नियमेन किं भविष्यति? कर्मत्वाद्याधिक्यस्य व्यावृत्तिः भविष्यति। तर्हि कर्मत्वाद्याधिक्यस्य तदा कटम इत्यत्र प्रथमा न भविष्यति, हे राम इत्यत्र प्रथमा न भविष्यति। तदर्थम तत्र मात्र संबोधने च सूत्रम आवश्यकम अस्ति एवं च कटम इत्यत्र प्रथमा न स्यात् तदर्थम मात्र ग्रहणम अपेक्षितम् इत्येव लिखति आदौ ग्रंथकारः द्रष्टव्यम्। कर्मत्वादि योग्यार्थक प्रातिपदिका चेत तदा तदरहित स्वार्थे इति प्रातिपदिकार्थेव इत्याकारक प्रत्यय नियमार्थम मात्र ग्रहणम। इस प्रकार के प्रत्यय नियम को सूत्रकार का मत है, सूत्रकार को अभीष्ट है। एतद् बोधयितुम एव मात्र ग्रहणम इत्यर्था न दोषः। कुत्र न दोषः? कटं करोति इत्यादौ प्रथमायाः प्राप्तिर्नास्ति। क्यों? तत्र तस्मिन् कटं करोति इत्यत्र कर्मत्वादि अन्वयस्य योग्यता वर्तते।
अतः कर्मत्वादि योग्यार्थकम जत्प्रातिपदिकम तस्मात् प्रथमा चेत तदा तदरहित कर्मत्वादि रहित स्वार्थे प्रातिपदिकार्थे इति अर्थकरणात् कुत्रचित् दोषः नास्ति। अतएव अग्रे ग्रंथकारः लिखति इदमेव मात्र ग्रहणम प्रातिपदिकार्थ मात्र इत्यस्मिन् सूत्रे इदमेव मात्र ग्रहणम कर्मणि द्वितीया इत्यादेः मदुक्त नियमत्वे मानम। इदमेव मात्र ग्रहणम कथयति कर्मणि द्वितीया इत्यस्मिन् सूत्रे कर्मण्येव द्वितीया इत्येव नियमः सूत्रकाराभिप्रेतः प्रत्यय नियमः एव सूत्रकारेण इष्यते मदुक्त नियमत्वे मानम। कर्मणि द्वितीया मदुक्त नियमः कः प्रत्यय नियमः प्रातिपदिकार्थे एव तथैव अत्रापि कर्मणि द्वितीया इत्यस्मिन् सूत्रे नियमः कर्मण्येव इति प्रत्यय नियमः सूत्रकाराभिप्रेतः। कर्मण्येव द्वितीया इति कथनेन तत्र प्रत्ययस्य व्यावृत्तिः न भवति अर्थान्तरस्य व्यावृत्तिः भवति। अतः कर्मण्येव द्वितीया इति कथनेन कर्मत्वाभाव समानाधिकरण अर्थान्तरस्य व्यावृत्तिः न तु प्रत्ययस्य। अतः प्रातिपदिकार्थे एव प्रथमा इति लाभः सिद्धः मात्रग्रहणं किमर्थं मात्रग्रहणं तु कथयति कर्मादियोग्यार्थक प्रातिपदिकात् चेत् प्रथमा इष्टा तदा कर्मत्वादिरहित स्वार्थे एतदर्थम एतम एनं बोधयितुं प्रत्यय नियमं बोधयितुं अत्र मात्रग्रहणम्। इदमेव मात्रग्रहणं कर्मणि द्वितीया इत्यादि मदुक्त नियमत्वे प्रमाणम्। अग्रे भवन्तः पश्यन्तु मात्रग्रहणाच्च सूत्रे मात्रग्रहण यतो हि प्रत्यय नियम पक्षे मात्रग्रहणस्य आवश्यकता अतएव ग्रंथकारः इदानीं सूत्रकाराभिप्रायं प्रतिपादयति। मात्रग्रहणाच्च सूत्रकारस्य प्रत्यय नियम पक्षः एव अभिमतः इति गम्यते। मया पूर्वम् उक्तं शेखरकारः कथयति मात्रग्रहणाच्च सूत्रकारस्य प्रत्यय नियम पक्षः एव अभिमतः इति गम्यते। सूत्रकारस्य प्रत्यय नियम पक्षः अभिमतः इति मात्रग्रहण बलात् गम्यते। यतो हि अर्थनियम पक्षे मात्रस्य आवश्यकता नास्ति। अहं कथयिष्यामि अर्थनियमस्य प्रतिपादनं करिष्यामि। अर्थनियम पक्षे मात्रस्य आवश्यकता नास्ति। कथम् इदानीं शृण्वन्तु। अर्थनियम पक्षे मात्रग्रहणं निरर्थकम्। नहीं कश्चित् सूत्रकारः एवं वाञ्छति यत् मत्पदं निरर्थकं स्यात् अतः मदीयं किमपि वचनं निरर्थकं न स्यात् अतः तादृशः एव नियमः सूत्रकारस्य अभिप्रेतः। तर्हि प्रत्यय नियम पक्षः सूत्रकारस्य अभिप्रेतः मात्रग्रहणबलात् किन्तु तद् अकरणरूपं लाघवं भाष्यकारमते मात्रग्रहणं न करणीयम् इत्याकारकं लाघवं भाष्यकारमते अस्ति। अतः भाष्यकारः कथयति अर्थनियमः अस्माभिः अंगीकर्तव्यः। अर्थनियमः कः अर्थनियमः कर्मणि द्वितीयैव कर्मणि द्वितीयैव इति कथनेन कर्मत्वाद्याधिक्ये कर्मणि द्वितीयैव इति नियमकरणेन कटम करोति इत्यत्र कर्मत्वाद्याधिक्ये प्रातिपदिकार्थापेक्षया तत्र कर्मत्वम् अधिकं भासते कर्मणि द्वितीया कटम करोति इत्यादौ। यदि कर्मणि द्वितीयैव इत्याकारक नियमः अर्थनियमः भाष्याभिप्रेतः अंगीक्रियते तदा कटं करोति इत्यादौ कट शब्दात् प्रथमा न प्राप्ता जं व्यावर्तयितुं मात्रग्रहणमासीत्। कथं न प्राप्ता प्रथमा मात्रग्रहणस्य प्रयोजनं मया प्रतिपादितं कटं करोति इत्यादौ प्रथमा न स्यात् किन्तु तत्र प्रथमा प्राप्ता एव नास्ति। अर्थनियमात् कथं कर्मणि द्वितीयैव इति कथनेन एव कारेण न प्रथमा तर्हि कर्माद्याधिक्ये एव प्रथमा न भविष्यति। अतः कर्मणि द्वितीयैव न प्रथमा इति कथनेन कटं करोति इत्यादौ प्रातिपदिकार्थस्य सत्त्वेपि कर्मादि अर्थस्य सत्त्वात् तत्र प्रथमा न भविष्यति एव कारेण प्रथमायाः व्यावृत्तिः। अतः यत्र प्रथमा विभक्तिं व्यावर्तयितुं कटमित्यादौ व्यावर्तयितुं यत् मात्रग्रहणं सूत्रे कृतमासीत् सूत्रकारेण तद् मात्रग्रहणं सर्वथा निरर्थकम् इति भाष्यकारस्य हार्दम्। अतएव मन्येऽहं भवद्भिः सर्वैरवगतं यत् प्रत्यय नियमः कः अर्थनियमश्च कः। यत्र एव कारः ततो अन्यत्र नियमः।
प्रातिपदिकार्थे एव नियमः इति प्रत्यय नियमः कर्मण्येव द्वितीया इति कथने प्रत्यय नियमः तर्हि कर्मण्येव द्वितीया इति कथनेन कर्मत्व समाना कर्मत्वाभाव समानाधिकरणार्थान्तरस्य व्यावृत्ति न तु प्रथमायाः अतः प्रथमा प्राप्ता जां व्यावर्तयितुं मात्रग्रहणम् किंतु कर्मणि द्वितीयैव इति कथनेन कटमित्यादौ प्रथमा न प्राप्ता द्वितीयैव प्राप्ता एव कारेण प्रथमायाः व्यावृत्तिः अर्थनियमेन अतः जां प्रथमां व्यावर्तयितुं मात्रग्रहणमासीत् तद् न करणीयम् इति भाष्याशयः इति प्रत्ययनियमः एवञ्च अर्थनियमः इति नियमद्वयं मया तावत् प्रदर्शितम् स्वयं ग्रंथकारः कथयति इदानीं शृण्वन्तु कथं भूतं नियमस्वरूपं ग्रंथकारः प्रतिपादयति मात्रग्रहणाच्च सूत्रकारस्य प्रत्ययनियमपक्षः एव अभिमतः इति गम्यते अनुमीयते अस्माभिः यतो हि सूत्रकारेण मात्रग्रहणं कृतं संबोधने च सूत्रं विरचितं किन्तु तद् अकरणलाघवेन संबोधने इत्याकारकं सूत्रं न कार्यं प्रातिपदिकार्थमात्रे यत्र मात्रग्रहणं न कार्यम् इति अकरण लाघवम् एव आधारीकृत्य भाष्यकारेण कर्मणि द्वितीयैव इत्याकारक अर्थनियमः उक्तः भाष्ये ग्रन्थे आगतः कर्मणि द्वितीयैव इत्याकारक अर्थनियमः भाष्ये उक्तः किमर्थम् अकरण लाघवेन किम अकरणं किन्न करणीयं मात्रग्रहणं न करणीयं संबोधने च सूत्रं न करणीयम् एतादृश संबोधने च मात्रग्रहण इत्यादि अकरण लाघवेन कर्मणि द्वितीयैव इत्याकारक अर्थनियमः भाष्ये आगतः उक्तः तर्हि अर्थनियमः आगतः पुनः श्रीमद्भिः ध्येयं कर्मणि द्वितीयैव इति कथनेन एव कारेण कस्य व्यावृत्तिः प्रथमायाः तर्हि कर्मणि सत्त्वे द्वितीयैव कटम करोति इत्यादौ कट शब्दात् प्रथमा प्राप्ता आसीत् कट कटत्वस्य प्रातिपदिकार्थस्य नियत नैयत्तेन भासमानस्य अर्थस्य वासत्वात् प्रथमा प्राप्ता आसीत् तां प्रथमां व्यावर्तयितुं मात्रग्रहणम् आसीत् किंतु एतादृशी व्यवस्था क्रियते जेन कटम इत्यत्र प्रथमा प्राप्तिः न स्यात् तदा मात्रग्रहणं स्वयमेव व्यर्थं भविष्यति तत् सः उपायः कः भाष्यकारः कथयति कर्मणि द्वितीयैव इति न तु प्रथमा तर्हि कटं करोति इत्यत्र कर्मत्वे सत्त्वे द्वितीयैव प्रथमा न भविष्यति अथवा अथा प्रथमायाः व्यावृत्तिः स्वयमेव सिद्धा तत्र प्रथमां व्यावर्तयितुं यद् मात्रग्रहणमासीत् तद् न करणीयम् इति अकरणरूपं महल्लाघवम् इति भाष्यकारस्यात् अभिप्रायः तात्पर्यम् मन्येऽहं सर्वैः भवद्भिरवगतम् अतएव अग्रे ग्रंथकारः कथयति अस्पष्टं च इदं सर्वं भाष्ये अर्थनियम पक्षः प्रत्ययनियम पक्षः पुनः श्रीमद्भिधेयं प्रातिपदिकार्थे एव प्रथमा इति प्रत्ययनियमः प्रातिपदिकार्थे प्रथमैव न द्वितीया इति अर्थनियमः कर्मण्येव द्वितीया इति प्रत्ययनियमः कर्मणि द्वितीयैव इति अर्थनियमः यत्र एवकारः ततो अन्यत्र नियमः इति शिष्टव्यवहारात् अतः एतत् सर्वं भाष्ये प्रदीपे च उद्योते च निरूपितम् इत्याहुः नागेशभट्टः कथयति आहुः इत्यस्य कुत्र अन्वयः परे नागेशभट्टेन आदौ उक्तमासीत् परे प्रातिपदिकार्थपदेन प्रवृत्तिनिमित्तदाश्रय मात्रस्य ग्रहणं तर्हि परे इति आहुः एतत् सर्वं नागेशभट्टः इदानीं प्रतिपादयति स्म यत् प्रातिपदिकार्थपदेन किं ग्राह्यं परिमाणमात्रे इति कथनेन किं ग्राह्यम् उदाहरणं कीदृशं देयं वचनमात्रे इत्यस्य किं तात्पर्यं किंच मात्रग्रहणस्य किं तात्पर्यं तत्रापि मात्रग्रहणे भाष्यकारस्य किं तात्पर्यम् इति सर्वं नागेशभट्टेन प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इत्यस्मिन् सूत्रे स्वीयं व्याख्यानम् अत्र कृतम् इदानीं प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा एतस्य सूत्रस्य विवरणं शेखरस्थ वाक्यमाधारीकृत्य सर्वं व्याख्यानम् अत्रैव अस्माभिः समाप्यते किंच इदानीं पुनः भवद्भिः श्रूयताम् अग्रिमं सूत्रं प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इदं सूत्रम् अत्रैव पूर्णतां गच्छति एतत् सूत्रे यत् शेखरकारेण उक्तं प्राचीनमतं नव्यमतं तत्सर्वं मया परिष्काररहितम् आदौ एव मया उक्तं
टीकायाम अन्येषु क्रोडपत्रेषु बहुपरिष्कारः प्रातिपदिकार्थस्य अन्यस्य वा वर्तते तत्र परिष्कारे भवतां प्रवेशः अग्रे भविष्यति इति मत्वा परिष्कार विषयणी चर्चा न कृता। केवल मौलिकं मूल ग्रंथमाधारीकृत्य प्राचीन नव्य सर्वं मतम तत्र आलोच्य भवतां पुरतः मया तावद् उपस्थापितं व्याख्यानं प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे एतत् शेखरस्थं सर्वं तावद् मया प्रपञ्चितम्। इदानीं पुनः संबोधने च सूत्रम् अस्मरामि। अग्रिमं सूत्रं संबोधने च तत्र पुनः भवद्भिः इदानीम् अवगम्यते यत् संबोधने च सूत्रं किमर्थम् आसीत्, किमर्थं करणीयम् आसीत्। यतो हि सूत्रकारस्य मतमस्ति प्रातिपदिकार्थ मात्रे। प्रातिपदिकार्थ मात्रे इत्यस्य तात्पर्यं प्रातिपदिकार्थे एव प्रथमा। प्रातिपदिकार्थे एव इत्यस्य कथनस्य तात्पर्यं कर्मत्वादियोग्यार्थक प्रातिपदिकात् चेत् तदा तद्रहित स्वार्थे तदा कटम इत्यादौ प्रथमा न प्राप्त कर्मत्वादि आदिना संबोधन पदार्थोपि ग्राह्य। तर्हि प्रातिपदिकार्थ मात्रे प्रथमा प्रातिपदिकार्थे एव प्रथमा इति कथनेन प्रातिपदिकार्थेतरस्य यस्य कस्यचित् अर्थस्य भानस्य सत्त्वे तत्र प्रथमा न भविष्यति। यथा कटं करोति इत्यादौ प्रातिपदिकार्थेतरस्य कर्मत्वादेः अर्थस्य सत्त्वात् तत्र प्रथमा न भवति, तथैव हे राम इत्यादौ प्रातिपदिकार्थेतरस्य राम रामत्वपुस्त्वात्यतिरिक्तस्य संबोधनस्य अर्थस्य भानात् अधिकस्य अर्थस्य अनैयत्येन प्रवृत्ति निमित्त तदाश्रयातिरिक्ते अतिरिक्तस्य अर्थस्य वा भानात् तत्र हे राम इत्यादौ प्रथमा न प्राप्ता। तदर्थं सूत्रारंभः संबोधने च चकारात् प्रथमा अनुवर्त्यते एतावता संबोधनाधिक्ये। तर्हि संबोधने प्रथमा संबोधनाधिक्ये वा प्रथमा। अत्र मतद्वयम्। यथा पूर्वसूत्रे आसीत् परिमाण मात्रे वा प्रथमा परिमाण पद स्वारस्यात् बलात् परिमाणस्य अधिकस्य सत्त्वे प्रातिपदिकार्थे वा प्रथमा। लिंगाधिक्ये वा प्रथमा प्रातिपदिकार्थे वा प्रथमा। तर्हि लिंगग्रहण सामर्थ्यात् प्रातिपदिकार्थे प्रथमा। तर्हि यथा लिंगग्रहण सामर्थ्यात् लिंगग्रहण सामर्थ्यात् लिंगाधिक्यं सोढव्यम् सामर्थ्यात् परिमाणाधिक्यं सोढव्यं तथैव संबोधने च सूत्रारंभ सामर्थ्यात् संबोधनाधिक्यं सोढव्यम्। संबोधने च सूत्रारंभ सामर्थ्यम्। तर्हि संबोधनस्य अर्थस्य प्रातिपदिकार्थापेक्षया अधिकं चेत् भासते तदा प्रथमा भविष्यति। तदर्थमेव सूत्रारंभः। तर्हि न प्राचीनैः उच्यते प्रातिपदिकार्थे वर्तमानं यत् प्रातिपदिकं ततः संबोधने प्रथमा इति प्राचीनानां मतम्। प्राचीनैः संबोधने अर्थे प्रथमा विधीयते, किन्तु नागेश भट्टः कथयति एवं समीचीनं नास्ति, संदर्भ विरोधः। पूर्वस्मिन् संदर्भे मया उक्तं प्रातिपदिकार्थे सर्वत्र प्रथमा। तटः तटीतटम् इत्यादावपि प्रातिपदिकार्थे प्रथमा। द्रोणाखार्याळकम् इत्यादावपि प्रातिपदिकार्थे प्रथमा। किन्तु प्रातिपदिकार्थे यत्र यत्र प्रथमा प्राप्ता नासीत् तत्र तत्र लिंगग्रहणं परिमाणग्रहणं कृतमासीत्। तथापि तथैव अत्रापि हेराम इत्यादौ प्रातिपदिकार्थातिरिक्तस्य संबोधनस्य अर्थस्य अधिकस्य सत्त्वात् प्रातिपदिकार्थे प्रथमा न प्राप्ता। अतः संबोधन ग्रहण बलात् सूत्र बलात् अत्र प्रातिपदिकार्थे स्वार्थे प्रथमा भविष्यति इति संदर्भ ग्रंथेन आगच्छति। अतः जैः कैश्चित् प्राचीनैः एवं प्रतिपादितं यत् प्रातिपदिकार्थे वर्तमानं यत् प्रातिपदिकं तस्मात् प्रातिपदिका संबोधने प्रथमा इति सर्वथा समीचीनं नास्ति। अपितु संबोधने सूत्रारंभ सामर्थ्यात् प्रातिपदिकार्थे वर्तमानं यत् प्रातिपदिकं ततः प्रातिपदिकार्थे प्रथमा। प्रातिपदिकार्थेतरस्य संबोधनस्य सत्त्वेपि तत्र प्रथमा भविष्यति सूत्रारंभ सामर्थ्यात्। यथा लिंगग्रहण सामर्थ्यात् परिमाणग्रहण सामर्थ्यात् अत्रापि संबोधने च सूत्रारंभ सामर्थ्यात् संबोधनस्य अर्थस्य अधिकस्य सत्त्वे प्रथमा भविष्यति प्रातिपदिकार्थे इति नागेशस्य हार्दिकं मतम्। अतएव नागेश भट्टः कथयति। इदानीं शृण्वन्तु। जलं पीत्वा अहं पुनः पाठयिष्यामि। शेखरे ग्रंथे आगच्छति। पश्यन्तु भवन्तः। संबोधने च इत्यस्मिन् सूत्रे किं लिखितं? तत्र वर्तमानात् इति पंक्तिः आगता। तत्र वर्तमानात् संबोधने अर्थे वर्तमानात् प्रातिपदिकात् स्वार्थे प्रातिपदिकार्थे प्रथमा।
संबोधनस्य अर्थस्य अधिकस्य सत्वात् पूर्व सूत्रेण प्रथमा न प्राप्ता तदर्थम सूत्रारंभः। तर्हि इयं प्रथमा प्रातिपदिकार्थे भविष्यति संबोधने अर्थे वर्तमानात् प्रातिपदिकात् स्वार्थे प्रथमा इति अर्थः सूत्रस्य ज्ञातम्। तर्हि संबोधन अर्थे वर्तमानं तत्र वर्तमानात् तत्र इत्यस्य अर्थः संबोधने संबोधने वर्तमानं यत् प्रातिपदिकं तस्मात् प्रातिपदिकात् प्रथमा स्वार्थे स्वार्थे प्रातिपदिकार्थे संबोधनाधिक्यं सोढव्यम् तस्य संबोधनस्य अन्वयः कुत्र भविष्यति किन्नाम संबोधनम् एतत् सर्वं क्रमेण अस्माभिः प्रतिपाद्यते सावधानेन भवन्तः सर्वे शृण्वन्तु। तत्र प्रथमं संबोधनस्य स्वरूपं किम् नागेशभट्टः विचारयितुम् इच्छति। संबोधनस्य स्वरूपं किम् तदनन्तरं संबोधन पदार्थस्य अन्वयः कुत्र तदनन्तरं संबोधन पदार्थान्वयस्य प्रयोजनं किम् कुत्र कुत्र संबोधनम संबोधन पदार्थस्य प्रयोजनं किम् एतत् सर्वम् अत्र सूत्रे विचारितं वर्तते। प्रथमं संबोधन स्वरूपं तदनन्तरं संबोधनस्य प्रयोजनं तदनन्तरं संबोधनस्य अन्वयः तदनन्तरं संबोधनान्वयस्य प्रयोजनम् इमानि प्रकरणानि क्रमशः अत्र सूत्रे शेखरकारेण वर्णितानि प्रकरणानि सन्ति क्रमशः अहम उपस्थापयामि। शेखर ग्रंथे आदौ संबोधनस्य किं स्वरूपम् इति निरूपितम्। तर्हि संबोधनस्य स्वरूपं किम् तर्हि शेखरकारः कथयति अभिमुखीकरणम् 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 इत्यस्य अर्थः अभिमुखी भावः गुरुणा तावदध्यापितः। अभिमुखीकरणम् इत्यस्य किम् अर्थः अभिमुखी भावः अभिमुखी भवनानुकूल कश्चित् व्यापारः व्यापारः हेराम इत्याकारक शब्द प्रयोग रूपः अवगच्छन्तु भवन्तः। अभिमुखी भवनम् अभिमुखीकरणम् एतत् फलं वर्तते। एतस्य फलस्य इदं च फलं व्यापारजन्यं। तर्हि व्यापारः कः शब्द प्रयोग रूपः कश्चित् प्रयोक्ता शब्दस्य प्रयोगं करोति हेराम इत्याकारक शब्द प्रयोगात्मक व्यापारेण तत्र संबोध्यमाने जने अभिमुखीकरण रूपं फलम् उत्पद्यते। अतः अभिमुखीकरणानुकूल व्यापारः प्रयोक्तुः व्यापारः। यः हे राम मां पाहि इत्याकार वाक्यस्य प्रयोक्ता तस्य व्यापारः वर्तते अभिमुखी भवनानुकूल व्यापारः अभिमुखीकरणानुकूल व्यापारः हे राम इत्याकारक शब्द प्रयोग रूपः तेन शब्द प्रयोग रूप व्यापारेण जन्यं फलम् अभिमुखी भवनं तावत् तत्तत् संबोध्यमाने जने ए इति तावत् स्वरूपम् आगच्छति। तस्मात् नागेशेन लक्षणं कृतम् अभिमुखीकरणं भवनं वा यत् संबोधनस्य स्वरूपं नागेशेन प्रतिपादितं तत्र कुतः नागेशेन अधिगतम् इदमेव लक्षणमस्ति इति लक्षणं संबोधनस्य कुतः प्राप्तं कुतः अधिगतं नागेशेन तस् एतस्य लक्षणस्य उपजीव्यं किम् अतः इदानीम् उपजीव्यम् उपस्थापयितुम् अहम् इच्छामि। नागेशभट्टः वाक्यपदीय ग्रंथस्य संबोधन स्वरूपं स्वीकृत्य संबोधनस्य इदं लक्षणम् अत्र उपस्थापितवान्। तत्र वाक्यपदीये संबोधन स्वरूपं किमासीत् द्रष्टव्यम्। सिद्धस्याभिमुखी भाव मात्रं संबोधनं विदुः प्राप्ताभिमुख्यो ह्यर्थात्मा क्रियासु विनियुज्यते इति भर्तृहरिः वदति। संबोधनस्य लक्षणं करोति सिद्धस्याभिमुखी भाव मात्रं केवलम् अभिमुखी भावः मात्रम् इत्यस्य अर्थः केवलं सिद्धस्य अभिमुखी भाव मात्रं संबोधनं वैयाकरणा विदुः अन्ये च विदुः। तर्हि सिद्धस्य सिद्ध पदार्थः का यदि सिद्धः न भवति तर्हि संबोधन से प्रयोगः एव नागच्छति। सिद्धस्य संबोध्यतावच्छेदक रूपेण ज्ञातस्य
संबोध्यतावच्छेदक रूपेण यह पदार्थ अस्माभिः ज्ञातः तस्मिन् ज्ञाते पदार्थे जद अभिमुखीकरणं तदेव संबोधनम। सिद्धस्य अभिमुखी भावः संबोध्यमानः जनः अस्माभिः पूर्वतः ज्ञायते। रामः कः जब संबोधयामि हे राम, रामः कः इति वयं जानीमहे पूर्वतः एव, तर्हि रामः सिद्धः, संबोध्यमानः रामः सिद्धः। संबोध्यतावच्छेदक रूपेण राम पदार्थं जानामि। यदि संबोध्यतावच्छेदक रूपेण राम पदार्थं न जानीमहे वयं, तदा हे राम मां पाहि इति वाक्य प्रयोगः न स्यात्। यतोहि रामं नैव जानामि, तदा कथं संबोध्यमानं प्रति संबोधनम् अस्माभिः करिष्यते। अतः संबोधनं तं प्रत्येव भवति यस्य ज्ञानं पूर्वतः भवति। यस्य ज्ञानं पूर्वं न भवति तं प्रति संबोधनं भवत्येव नहीं। अहं कलियुगे उत्पत्स्यमानं, शृण्वन्तु भवन्तः, अस्मिन् कलियुगे उत्पत्स्यमानं भगवन्तं श्रीचरणं नैव जानामि। कलियुगस्य कस्मिन् चरणे भगवान् प्रादुर्भविष्यति इति नैव वयं जानीमहे। किन्तु अतएव कलियुगस्य कस्मिन् चरणे भगवान् उत्पत्स्यते इति नैव वयं जानीमः। अतएव संबोधनम् इदानीं नैव अस्माभिः कर्तुं शक्यः। हे कल्कि इति संबोधनं कर्तुम् अशक्यः। हे कलियुगे उपासित लोकः इति कर्तुम् अशक्यः। कथम् इदानीं नोत्पन्नश्चेत् न ज्ञातः, अतः तं प्रति संबोधनं कर्तुं सर्वथा दुस्सहम्। तस्मात् सिद्धस्य संबोध्यतावच्छेदक रूपेण ज्ञातस्य पदार्थस्य अभिमुखी भाव मात्रं संबोधनम्। न अभिमुखः अनभिमुखः अभिमुखः संपद्यते एवं अभिमुखी भावः इत्यस्य अर्थः सम्मुखी भावः। न अभिमुखः अनभिमुखः अभिमुखो भवति, अभिमुखः संबध्यते स एव भावः अभिमुखी भावः। एवञ्च सम्मुखी भाव इत्यर्थः। तर्हि सिद्ध पदार्थस्य यः अभिमुखी भावः, ज्ञात पदार्थस्य यः अभिमुखी भावः, अभिमुखी भाव रूपं यत् फलं तदेव संबोधनं भवन्तः सर्वे जानन्ति। एतस्य प्रयोजनं किमस्ति अग्रे कथयति भर्तृहरि। प्राप्ताभिमुख्यो ह्यर्थात्मा क्रियासु इति विनियुज्यते। इमम् अमुम श्लोकम पद्यम आधारीकृत्य अस्मिन् सूत्रे शेखरकारेण प्रक्रमशः तावद् निरूपणं कृतम्। सर्वप्रथम संबोधनस्य स्वरूपं संबोधनम् अभिमुखीकरणं। यतो हि आगतमासीत् सिद्धस्य अभिमुखी भावमात्रं संबोधनं विदुः, तदनन्तरं प्रयोजनम् आगतम्। अतएव शेखरकारः कथयति मूले तत्फलं प्रवृत्ति निवृत्ति। संबोधनस्य फलं प्रवृत्ति निवृत्ति, द्विवचनं प्रवृत्तिश्च निवृत्तिश्च इति प्रवृत्ति निवृत्ति। तर्हि वाक्पदीयेऽपि आगतं प्राप्ताभिमुख्यः ह्यर्थात्मा हि इत्यस्य अर्थः यतः प्राप्ताभिमुख्यः अयम् अर्थात्मा। अतः एतस्य अर्थात्मनः जनस्य संबोध्यमानस्य क्रियासु विनियुज्यते, क्रियासु विनियोगः। तर्हि प्राप्ताभिमुख्यः प्राप्तम् आभिमुख्यं जेन असौ प्राप्ताभिमुख्यः। प्राप्तम् आभिमुख्यं जेन असौ प्राप्ताभिमुख्यः। कः प्राप्ताभिमुख्यः? अर्थात्मा। अर्थपूर्णश्चासौ आत्मा अर्थात्मा। पूर्णपदस्य लोपः साक्पार्थवादीनां सिद्धे उत्तरपदस्य लोपस्य उपसंख्यानम्। यथा देवपूजकः देवब्राह्मणः, देवश्चासौ पूजकः देवपूजकः, स चासौ ब्राह्मणः तथैव अर्थस्य पूर्णः अर्थपूर्णः अर्थपूर्णश्चासौ आत्मा अर्थात्मा। पूर्णपदस्य लोपः। तर्हि अर्थपूर्णः अर्थात्मा
संबोध्यमानः जनः अर्थात्मा आहोषित अर्थते बोध्यते असौति अर्थ एव रूपम आत्मम आत्मा जस्य तत् सा असौ अर्थात्मा संबोध्यमानः जनः तर्हि अर्थपूर्णश्चासौ आत्मा अर्थात्मा इति वाक्पदीकारेण व्याख्यानं कृतम्। एवं भूतः कश्चित् अर्थात्मा प्राप्ताभिमुख्यः यतः आभिमुख्यं प्राप्तः अर्थात्मा कश्चित् एवं भूतः यतः अतः तस्य अर्थात्मना पुरुषस्य संबोध्यमानस्य जनस्य कुत्रान्वयः क्रियासु विनियोगः यतो हि अभिमुखी भावः किमर्थं क्रियायां प्रवृत्त्यर्थम् तर्हि सिद्धस्याभिमुखी भावमात्रं संबोधनं विदुः प्राप्ताभिमुख्यो ह्यर्थात्मा क्रियासु विनियुज्यते। कथं क्रियासु विनियोगः क्रियासु विनियोगे किं प्रयोजनम् अतः एतत् सर्वं नागेशभट्टेन अत्र निरूपितम्। अहम् इदानीम् अत्यन्तं परिश्रान्तोऽस्मि अतः अत्रैव स्वकीयं व्याख्यानम् अद्य अहं समापयामि। पुनः तावत् श्वः यथाक्रमं भविष्यति। सर्वेपि श्रोतारः साधुवादार्हाः धन्यवादाः। अहं नमस्करोमि। धन्यवादाः।